विष्णु विष्णुसहस्राम स्त्रोत्र ओं विष्णु विष्णुर्वश्कारो भूतभव्य भवत्भु भाव भूतात्मा भूतभावन भूतात्मा परमात्मा च मुक्ता ही गतिय पुरुषः साक्षी क्षत्रो अक्षर एवच योगो योगविदां नेता प्रधाना पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तम सर्वा शर्वा शिवस्ताणुर्भूतादैन्यधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयं भोः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिदनो दाता विदाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोऽमरत्प्रभुः विश्वकर्मा मनोस्त्वष्ट स्थविष्ठस्तविरुध्रुवः अग्रह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दन प्रभुतस्तृककुब्धां पवित्रं मङ्गलं परम् प्राणद प्राणो ज्येष्रेष्ठ प्रजापति हिण्यगर्भो भूगर्भो माधव मधुसूदन ईश्वर धनवी मेधावी विक्रमा क्रम अनुतमो दुरादर्श कृत कृतिम्वान्न प्रजाभवः विश्वरेता प्रजावत्सरोल प्रत्यय सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वातिरच्युतं वृषाकपिरमेयात्मा सर्वयोगमिनिःस्रतः वसुर्वसुम्ना सत्यः समात्मा समितः समः अमोघ पुण्डरीकाक्षु वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर् विश्वयोनिः स्मृतिश्रवाः अमृतः शाश्वतः स्थाणु स्थाणुर्वरारोहो महातपः सर्वज्ञः सर्वविधानो विक्षुकसेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदिकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्वायुः चतुर्द्रष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजम् अनघोविजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रवाम्नप्रांशु प्रांशुर्मोगशुचिरुर्जितः अतीन्द्रसंग्रहसर्गो धृतात्मा नियमो यमः वेदो वेद्यः सदा योगी वीरहामाधवो मधु अतीन्द्रियो महाबाय महामायो महोत्सावो महाफल महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्यतिः निर्देश्य वपुः श्रीमन् मे आत्मा महाद्रिद्रकः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरिर्चिर्दमनो हंसः भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वद्रकसिंहः सन्दाता सन्धिमा स्थिरः अजो धूर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमोदाम सत्यसत्यपराक्रमः निमिषो अनिमिषः सृग्वि वाचस्पतिरुदारतिः अग्रणेर्ग्राह्मणः श्रीमान् न्यायोनेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रपाद आवर्तनो निवर्तात्मा सम्मृत संप्रमर्दनः अहं संवर्तको वह्निरनिलोदरणिधर विश्वद्रग, विश्वदृग् विश्वभोगविभुः सत्कर्ता सत्कृतः साधुर् जनुर्नारायणो नरः असङ्ख्ये प्रमेयात्मा विशिष्टशिष्टपृच्छचिः सिद्धार्थसिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः शूजो दुर्दरो वाग्मी महेन्द्रो वसुदो वसुः नयकरूपो प्रद्रूपम सेविविष्ट प्रकाशनह ओजस्य ज्योतिर्तिधरह प्रकाशात्मा प्रतापनह रिद्धस्पष्टाक्षरो मंत्रह चंद्र चन्द्राम्बास्कर दीति युति, भास्कर युतिहि अमृतां शुद्ध बवोबानोह शशबिन्दु सुरेशवरह ओषनम जगतह सेतुह काम भूतभव्यभवन्नाथः पवनपावनोऽनलः कामः कामकृतकान्तः कामकामप्रदः प्रभुः युगादिकृदयुगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजितनन्तर्जित इष्टो अविशिष्टः शिष्टेष्टः शिखण्डे नौशो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्मयीधरः अच्युत प्रतितः प्राणः प्राणदो वासवानुजः अवां निधिरधिष्ठान नमप्रमत्तः प्रतिष्ठितः स्कन्द स्कन्दधरो वरदो वासुदेवो बृहदमानुराधिदेव पुरन्दरः अशोकस्तरणस्तारः शूरशोरीजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिभीक्षणः पद्मनाभोऽरविन्दाक्षः पद्मगर्भशरीरव्रतं महर्धिर्हृदो वृद्धात्मा महाक्षो गरुडत्वजः अतुलह शरपो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः रोहितो मार्गो हेतोर्दाोदरः सः महीधरो महाभागो वेगवान् मिताशन क्षोपणो देवः श्रीगर्भः परमेश्वरः करणं करणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानं संस्थानस्थानो द्रुवः पररधिः परमस्पष्टः तुष्टः पुष्टेक्षणः रामो विरामो विरजो मार्गो नयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमं वैकुण्ठपुरुषप्राणप्रणदप्रणवपतुः हिरण्यगर्भशत्रूङ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शन कालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बिजम वयम् अर्थो अनर्थो महाकोशो महाभोगो महादनः अनिर्वीणः स्थविष्ठोऽः धर्मयूपो महामखः नक्षत्री क्षमक्षामः महा समीहनः यज्ञ यज्ञो महेजश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्व ज्ञान उत्तम सुव्रत सुमुख सूक्ष्म सुखोख सुखद मनोहरो मनोहरोजित क्रोधो वीरबाविदारण स्वापन स्वशोव्यापी नेकत वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभ सदरम्क्षर अभिज्ञाता सहस्रांशुर्दत्ता कृतलक्षण गभस्ती नयेह सतस्थ सिंह भूत महेश आदिदेव महादेव देंशो देंवृद्गु उत्तरो गोपतिर्गोता गणगम्य पुरातन हा। शरीरभूत ब्रदभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो आम्रतपः सोमः पुरुषपुरुषोत्तमः विनयो जय सत्यसन्धो दासारः सततां पतिः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्बोनिधिरनन्तात्मा मोहमोह तदीशयंत अजो महारस्वाभाव्यो जिता मित्र प्रमोदन हम आनंदो नंदनो नंद सत्यधर्म त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञ कृति मेदिनीपति त्रिपद त्रिदशाध्यक्षो महासंग कृतांतकृत्त महावराहो गोविन्दः सुषेणकनकाङ्गदी गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गो अजितः कृष्णो दृढशङ्कर्ष्णो अच्युतः वरुणो वरुणो वृक्षः पुष्कराक्षो महामनः भगवान् बगहानन्दी वनमालिहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णोर्गतिसत्तमहं सुधन्वाखण्डपरशुरदारुणो द्रविणप्रदहं दिवि सृक् सर्वदृगव्यासो वाचस्पतिर्यो निजहं त्रिसामा सामगासाम निर्वाणम्बेषजाजम्बिखक संन्यासकृच्छमाशान्तो निष्ठाशान्तिः परायणम् शुभांग शाद्रेष्ठ कुमुदकुलेश गहितो गोपतेर्गुप्ता वृषभ्राक्ष वृषप्रियम अनिवर्ती श्रीवत श्रीवत्सव श्रीवास श्रीपते श्रीमतांबर श्री द श्रीनिवासः श्रीनिधि श्रीविवावनः श्रीधरः श्रीकरः श्रेयः श्रीमां लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा शतकीर्त्यस्य छिन्नसंशयः मुदीर्ण सर्वतश्चक्षुरणीशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चुष्मानर्चितः कुम्भो विशुद्धात्मा विशोदनः अप्रतिरतः प्रत्युन्नो अमितविक्रमः कालनेमिनिहाविरः शूरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहरिः कामदेव कामपाल कामिकान्तकृतागमः अनिर्देश्यवपरविष्णुर् वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद ब्रह्म ब्रह्मब्रह्मविवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्मा महातेजा मुहोरकः महाक्रतुर्महायज्वा महायज्ञो महाह स्व स्तव्य स्तव प्रियोत्र स्तुतिण प्रिय पूर्णपुरिता पुर पुण्य पुण्यकर्तिर्नाम मनोजस्तीर्थकर वसुरेता वसुप्रद वसुप्रदो वासुदेव वसुवसुम सद्गतिः सद्कृतिः सत्ता सद्भूतिः सत्परायणः सद सुरश्रेणो यदुश्रेष्ठ शन्निवासुयामुनः भूता भूतावासो वासुदेव सर्वासुनलयो अनलः दर्पः दर्पदो द्रप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनेकशभः कः किं यदत्तपद्मनुत्तमं मा लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदि ग्रताशील शून्यो ग्रताशीलचलस्तचलहम् अमानी मानदो मान्य लोकस्वामी त्रिलोकद्रक सुमेधाधोधन्य सत्य मेधाधराधर तेजोवृषोद्युतिधर सर्वशस्त्रतांबर प्रग्रहो निग्रह विग्रो नेकसो गदाग्रज चु चुहु चतुर्वर युह चुर्गति चतुरात्मा चतुर्भाव चतुर्वेद विदेक समावर्तो अनिवर्तात्मा दुर्जयो दुरति क्रम दुर्लभो दुर दुर दुर्गमो दुर्ग दुरावासो दुरारिहा शुवांगो लोकसारंग सुत सुतन तो स्तंर्दन इंद्रकर्मा महाकर्मा कृतकर्मा क्रत कृताग्रमा हं उत्बवह सुंदरा सुंदो रत्नावलावह सुलोचना हं अर्को वाजासनेश्रंगी जैन्ता सर्विच्छयि स्वर्ण बिंदु रक्षो बिंयं सर्ववागीश्वरेश्वरा महार्दो महागर्तो महा महा कुमुदो कुमुदा हं पावनो अनिलः अमृतांश अमृत वपुः सर्वज्ञ सर्वतोमुखं सुलभसुव्रतः सिद्धं शत्रुजिशत्रुतापनः न्यगिर्नग्रियो द्वम्बरो अश्वत्थः चाणुरान्ध्रनिषूदनः सहस्रार्चि सप्तजीवः सप्ते दासप्तवाहनम् अमूर्तिरनगो अचिन्त्यो भयकृद्भयनाशनः अणुर्वृहद् कृशः स्थूलो गुणप्रिण्यर्गुणो महान् अद्रतः स्वद्रतः स्वास्यः प्राङ्गवंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमः श्रमणः अक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुदंडो दंडो, दंडो दमयिता दम अपराजित सह सर्वस नियंत्रो यम सत्मांसात्त्क सत्य अभिप्रायः धर्म औरः प्रियकृत प्रियाियृत्वर्धन विहाय सकतिर्ज्योतिचिर्ुत हुत विभु हुत विभु रविर्विरोचन सूर्य सवितालोचन अनुतुभोक्ता सुको निखजुअग्रज अनवीणा सदा मर्षि लोकाधिष्ठानभुत सनातन सनातनतम कपिल स्वस्तिदस्वस्तिकृतस्वस्ति स्वस्ति भोक् स्वस्ति, स्वस्ति स्वस्ति, स्वस्ति दक्षिणा रुद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः शब्दातिकशब्दसः शिशिर शर्वरिकरः अक्रूर पेशलो दक्षो दक्षिण अक्षमीणाम्बरः विद्वत्तमो वितभय पुण्यश्रवणकीर्तनम् उत्तारणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः विरहारक्षिणः सन्तो जीवनापर्यवस्थितम् अनन्तरूपो अनन्तश्रीः जितमन्योर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनातिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिः भीम भीमपराक्रमम् अपराध आधारनिलयो धाता पुष्पहासप्रजागरम् उद्वर्वगः शतपथाचारः प्राणदाप्रणवप्रणः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वाविकात्मा जन्म मृत्यु जराति गहम भूर्भुवः यज्ञो यज्ञपतिर्यज्वा यज्ञंगो यज्ञवाहन यज्ञभृत यज्ञकृत यज्ञी यज्ञभुग यज्ञसाधन यज्ञांतकृत यज्ञगुह्य अन्नम अन्नादेव च आत्मयोनिः स्वयं जातो वेखानसामगायन देवकीनन्दनस्रष्टा क्षितिशपापनाशनः शङ्खभृन्दके चक्री शारङ्गधन्वाघदातरः रथाङ्गपाणिरः पाणिः अक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नम इति